क्लीं वन्दनमाना श्रीपादकामावाहयामि स्थापयामि पूजयामि ओम ऐं क्लीं सौः ब्लूं मोहनवान् श्रीपादकामावाहयामि स्थापयामि पूजयामि सः उन्मादनावादा श्रीपादकामावाहयामि स्थापयामि पूजयामि पंचास्याग्नेषु पंचकावाचनो ఇప్పుడు బయట కోణాలలో వేస్తూ ఉండండి ఓం ఐం క్లీం సౌః హ్రీం కామరాజ శ్రీపాదకామావాహయామి స్థాపయామి పూజయామి ओम ऐं क्लीं सौः क्लीं मन्मथ श्रीपादकामावाहयामि स्थापयामि पूजयामि सौः ऐं गन्धर्व श्रीपादकामावाहयामि स्थापयामि पूजयामि ओम ऐं क्लीं सौः ब्लूं मकरकेतन श्रीपादकामावाहयामि स्थापयामि पूजयामि सौः श्री मनोभव श्रीपादकामावाहयामि स्थापयामि पूजयामि श्रीमन्महादेवदेव्यै नमो नमः राजमातङ्गेश्वर्यै नमो नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते ॐ ऐं ह्रीं श्रीं ऐं क्लीं सौः ॐ वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः माध्वीर्येण सन्तोषधीः मदनक्तमदोषश्री मदमान्नो वनस्पतिर्मदमागुन्मस्तु सूर्यः माध्वीं गावो भवन्तुनः स्वादुर्मित्राय वरुणाय वायुवे बृहस्पतये मदमागुं मधाभ्यः चन्द्रमन्दिरमयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमणमभमिनीं यस्यां हिरण्यं विन्ध्येयं गामस्वं पुरुषाणहम् अश्वपूर्वाभृतमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवी जुषदां हंसोऽस्मितां हिरण्यप्रा